नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवम् इदानीं विसर्गसन्धिप्रकरणं। विसर्गानां यः सन्धिः भवति सः विसर्गसन्धिः इति कथ्यते। तथा च अत्र भवन्तौ इदानीं विसर्गसन्धिं पठितुम् उपक्रमते। इतः पूर्वं भवन्तः संज्ञाप्रकरणं, परिभाषाप्रकरणम्, अत्सन्धिप्रकरणं, प्रकृतिभावप्रकरणम् एवं हल्सन्धिञ्च पठितवन्तः, परन्तु उभौ न पठितवन्तौ, एते पठितवन्तः। इदानीं विसर्गोऽपि वर्णः एव। वर्णश्च द्विविधः भवति, अज्वर्णः हल्वर्णश्च। तत्र अयं विसर्गः हल्वर्णे वर्तते। अतः हल्सन्धिमध्ये एव अस्यापि पाठः करणीयः आसीत्। तथापि श्रोतॄणां छात्राणां प्रतिपत्तिसौकर्याय अर्थात् सम्यक् ज्ञानार्थम् अर्थात् विसर्गस्थानिककार्यसन्धेः सति झटिति इदं प्रकरणं विलोक्य सुखेन याथार्थ्यनिश्चयः स्यात् इत्येतदर्थम् अत्र विसर्गसन्धिः इति प्रकरणं पृथक् परिकल्पितं वर्तते। अस्मिन् प्रकरणे भट्टोजीदीक्षितेन सामान्यतः कौमुद्यं 12 सूत्राणि इति मन्ये। 12 सूत्राणि एवं 5 वार्तिकानि अपि व्याख्यातानि। तत्र प्रथमं सूत्रं तावत् एवं वर्तते, विसर्जनीयस्य सः इति। यद्यपि इदं सूत्रं हल्सन्धिप्रकरणे संस्कर्ता इति रूपनिष्पत्तिप्रसङ्गे एव तत्र निरूपितं वर्तते, तथापि अत्र विसर्गस्य विधीयमानं कार्यम् इति मत्वा पुनरेकवारम् अत्र स्मारयति। विसर्जनीयस्य सः इति द्विपदात्मकं सूत्रं, विसर्गस्य सत्वविधायकं द्विपदात्मकम् इदं सूत्रं वर्तते। अत्र विसर्जनीयस्य इति षष्ठी एकवचनान्तं पदं, सः इति प्रथमा एकवचनान्तं पदञ्च वर्तते। विसर्गस्यैव अपरं नाम विसर्जनीयः इति पर्यायपदं तत्। विसर्गस्यैव अपरं नाम विद्यते विसर्जनीयः इति। तथा च सूत्रार्थः भवति, अत्र खरि च इति सूत्रेण खरि इत्यनुवर्तते। तथा च खरिपरे विसर्जनीयस्य सः स्यात् इति सूत्रार्थः सम्पद्यते। अस्य उदाहरणं भवति विष्णुः त्राता इति। अत्र विसर्गानन्तरं त्राता इत्यत्र त्रा इत्यत्र तकारः कर् प्रत्याहारबोध्यः वर्णः वर्तते। अतः विसर्गस्य सत्वं जायते। तेन विष्णुस्त्राता इति रूपं सिद्ध्यति। यद्यपि इदं सूत्रं पूर्वमुक्तवान् खलु, हल्सन्धिप्रकरणे संस्कर्ता इति प्रयोगस्य सिद्धिकाले कौमुदीकारेण व्याख्यातं वर्तते, तथापि विसर्जनीय पद अनुवृत्तिप्रदर्शनाय अर्थात् अत्र उत्तरत्र सर्वत्रापि वाशरी इति सूत्रम् आगच्छति, शर्परे विसर्जनीयः इत्यादि सूत्राणि, तत्र सर्वत्रापि विसर्जनीयस्य इति पदस्य अनुवृत्तिः भवति। तत् कथम् इति चेत् अनेनैव सूत्रेण इति पुनः ज्ञापयितुं स्मारयितुम् अत्रापि पुनः स्मारितवान् वर्तते इति। तत्र उदाहरणं विष्णुः त्राता, विष्णुस्त्राता इति रूपं भवति इति ज्ञातवन्तः इति मन्ये अहम्। एवम् अनन्तरं सूत्रं विद्यते शर्परे विसर्जनीयः इति। अत्र शर्परे इति
सप्तमी एकवचनान्तं पदं वर्तते। विसर्जनीयः इति प्रथमा एकवचनान्तं पदं वर्तते। एवञ्च द्विपदघटितं सूत्रमिदं वर्तते, पदद्वयं वर्तते अत्र। अस्मिन् सूत्रे विसर्जनीयस्य सः इति सूत्रात् विसर्जनीयस्य इति पदम् अनुवर्तते। शर्परे इत्यत्र शर् नाम श श स बोधकः प्रत्याहारविशेषः वर्तते। अर्थात् शर् परः यस्मात् सः शर्परः तस्मिन् इति बहुव्रीहिसमासः वर्तते अत्र। बहुव्रीहि श्रूयते वा? तथा च बहुव्रीहिसमासः वर्तते अत्र। बहुव्रीहिसमासे तावत् अन्यपदार्थस्य प्राधान्यं विशेष्यत्वं वा भवति, तन्मास्तु। शर्परे इति विशेषणपदं भवति, विशेष्यरूपः अन्यपदार्थः अर्थात् खर्वर्णः, अर्थात् शर्परे खरि इति। तथा च सूत्रार्थः एवं भवति, शर्परे खरि परतः विसर्जनीयस्य विसर्जनीयः स्यात् इति। इदानीं तस्य उदाहरणं पश्यामः चेत् स्फुटीभविष्यति। तत्र उदाहरणं वर्तते किमिति, घनाघनः क्षोभणः इति। घनाघनः क्षोभणः इत्यत्र तत्र किं भवति, किमिति, घनाघनः इत्यत्र विसर्गः विद्यते। तादृशविसर्गस्य शर्परे खरि परे, अर्थात् तत्र यद्यपि शर्परे खर्वर्णः नाम क्षोभणः इत्यत्र क्ष इति, तत्र क्ष इत्यत्र कवर्गः अर्थात् आरम्भे ककारः वर्तते, अनन्तरं मूर्धन्यषकारः वर्तते। अहं पूर्वमुक्तवान् क एवं श अनयोः योगे क्ष इति भवति। अयं वर्णः अन्य एव वर्णः इति न मन्तव्यः। ककारशकारयोः योगे क्ष इति वर्णः भवति। तत्र ककारः प्रत्येकवर्णः एवं शकारः अपि, अनयोः योगे क्ष इति वदामः तावदेव। तथा च अयम् अन्य एव वर्णः इति न ज्ञातव्यः, संयुक्तवर्णः एषः। तथा च तत्र शर्परक अर्थात् शर् नाम श इत्यत्र शकारः शरि अन्तर्भवति। तथा च तादृशवर्णस्य परे वर्तते शर्वर्णः, पूर्ववर्णः कर्वर्णः वर्तते ककारः। अतः अत्र विसर्जनीयस्य विसर्जनीय एव स्यात्, न त्वन्यत्, न अन्यवर्णः। यद्यपि अत्र कः वर्णः भवति इत्युक्ते, तत्र विसर्जनीयस्य सः इति सूत्रेण विसर्गस्य सः सकारः प्राप्तः, परन्तु तं बाधित्वा सकारं बाधित्वा तत्र कुप्पो कप्पौ च इति सूत्रेण जिह्वामूलीयं प्राप्तं, तमपि बाधित्वा अनेन सूत्रेण शर्परे विसर्जनीयः इति सूत्रेण अत्र किं भवति, विसर्ग एव भवति इत्यभिप्रायः। विसर्गः एव आगत्य तत्र एवं घनाघनः क्षोभणः इति रूपं भवति। एवं कः त्सरुः इत्यस्ति। कः त्सरुः इत्यत्रापि त्सरुः इत्यत्र सकारः शर्वर्णः कर्वर्णात् परे विद्यते। तथा च तकारः कर्वर्णः इति कृत्वा तत्र विसर्गस्य विसर्ग एव भवति इत्यभिप्रायः। अवगतं वा? अवगतं वा? तत्र एकदा अहं वाक्यं पठामि, तत्र पश्यन्तु। वाक्यं तावत्, विसर्जनीयस्य सः विष्णुस्त्राता शर्परे विसर्जनीयः, खर्परे शरि विसर्जनीयस्य विसर्जनीयः, न त्वन्यत्, कः त्सरुः, घनाघनः क्षोभणः, इह यथायथं सत्वं जिह्वामूलीयश्च न। अर्थात प्रथमं सत्वं प्राप्तं, तत्र सत्वं न भवति, अर्थात विसर्जनीयस्य सः इति सूत्रेण सत्वम्। एवं घनाघनः क्षोभणः इत्यत्र
जिह्वामूलीयं प्राप्तं तदपि न भवति। तथा च तत्र किं भवति, विसर्ग एव भवति न त्वन्यत् इति। एवम् अवगतं खलु? आम्। अनन्तरं सूत्रं विद्यते वा शरि इति। इदानीं विसर्गस्थाने विकल्पेन विसर्गविधायकम् इदं सूत्रं वर्तते, वा शरि इति। अस्मिन् सूत्रे अर्थात् पदं द्वे पदे स्तः। अस्मिन् सूत्रे द्वे पदे, द्विपदात्मके सूत्रे तत्र वा इति विकल्पवाचि अव्ययपदं वर्तते, शरि इति सप्तम्यन्त एकवचनान्तं पदं वर्तते। तथा च अत्र विसर्जनीयस्य सः इति सूत्रात् विसर्जनीयस्य इति पदस्य अनुवृत्तिः भवति। एवं शर्परे विसर्जनीयः इति सूत्रात् अत्र विसर्जनीयस्य विसर्जनीयः इति प्रथमान्तं पदमपि अनुवृत्तिः भवति। तथा च अत्र एवं अर्थात् तत्र विसर्जनीयस्य सः इति सूत्रात् षष्ट्यन्तं पदम् अनुवर्तते। अत्र शर्परे विसर्जनीयः इति सूत्रात् प्रथमान्तं विसर्जनीयः इति पदम् अनुवर्तते। एवञ्च सूत्रार्थः एवं भवति। इदानीं शरिपरे विसर्गस्य स्थाने विकल्पेन विसर्ग एव स्यात् इति। एवं खलु? तथा च तत्र शरिपरे विसर्जनीयस्य विसर्जनीय एव वा स्यात्, वा इत्युक्ते विकल्पेन स्यात् इत्यर्थः भवति। तथा च तत्र उदाहरणं भवति, पश्यतु। तत्र उदाहरणं किमिति, हरिष्येते इत्यस्ति वा? किं हरिष्येते, हरिष्येते इति खलु? एवं हरिष्येते इत्यस्ति। हरिः शेते इति। हरिः शेते इत्यत्र विसर्गः वर्तते। तत्र शर्परे यद्यपि विसर्जनीयस्य सः इति सूत्रेण सत्वं प्राप्तं, तत्र पूर्वं सत्वं कुतः, खर्वर्णे परे तत्र विसर्जनीयस्य सः इति सकारः उक्तः वर्तते। खर्वर्णे तावत् शर्वर्णः अपि अन्तर्भवति खलु? अतः शर्वर्णे परे अपि तत्र विसर्जनीयस्य सः इति सत्वं प्राप्तं। परन्तु अनेन सूत्रेण तत्र सत्वं नित्यतया प्राप्तं, परन्तु तत्र किं करोति, अनेन सूत्रेण विकल्पेन अत्र विसर्गः एव विधीयते। तथा च विसर्गः आगत्य किं भवति, हरिः शेते इत्येव तिष्ठति। हरिः शेते इति। अत्र यदि विकल्पः इत्युक्तवन्तः, अतः पक्षे अत्र विसर्गः अर्थात् हरिः शेते इति साधु, परन्तु यदा तावत् विसर्गस्य विसर्ग एव न भवति तदा किं भवति इत्युक्ते, हरिस् शेते विसर्जनीयस्य सः इति सकारः भवति। सकारे कृते तत्र विद्यमानसकारस्य स्तोश्चुनाश्चुः इति सूत्रेण सकारतवर्गयोः शकारचवर्गाभ्यां योगे शकारचवर्गौ स्तः इत्युक्तत्वात् अत्र सकारस्य शकारः आगच्छति। तथा च तत्र किं भवति, हरिष्येते इति रूपं सिद्ध्यति इत्यभिप्रायः। अवगतं वा? अनन्तरम् अत्रैव एकं वार्तिकं विद्यते, किमिति, कर्परे शरि वा विसर्गलोपः वक्तव्यः इति वार्तिकमेकम् आगतं। तत्र कर्परे शरि वा विसर्गलोपो वक्तव्यः इति। अत्र खर्परः यस्मात् सः खर्परः इति बहुव्रीहिसमासः वर्तते। तथा च यत्र विसर्गात् परः खर्परकः शर्प्रत्याहारः भवति तत्र विकल्पेन विसर्गलोपः अपि जायते इत्यभिप्रायः। विसर्गलोपः तथा च तत्र उदाहरणं वर्तते, रामः स्थाता इत्यस्ति। रामः स्थाता इति। यद्यपि अत्र रामः स्थाता इत्यत्र किं भवति इत्युक्ते,
रामः स्थाता इत्यत्र विसर्गस्य विसर्जनीयस्य सः इति सूत्रेण सकारः प्राप्तः। तं सकारं प्रबाद्य तत्र किं भवति, अनेन अर्थात् वाशरि इति सूत्रेण तत्र विसर्गस्य विसर्ग एव भवति। तत्र विसर्गस्य विसर्गे एव प्राप्ते तदा तं बाधित्वा विसर्गं बाधित्वा अनेन वार्तिकेन किं कर्परे शरिवा विसर्गलोपः इति वार्तिकेन तत्र विसर्गस्य लोपः भवति। तथा च तत्र किं भवति, रामस्थाता इत्येव तिष्ठति। रामः इत्यत्र विद्यमान विसर्गलुप्तः भवति। तथा च रामस्थाता इति। परन्तु अत्र वा इत्युक्तवान्, विसर्गलोपो वक्तव्यः वा, विकल्पेन भवति इति। अतः यदि अनेन वार्तिकेन यदि विकल्पेन लोपः भवति तदा किं भवति, तत्र वाशरि इत्यनेन सूत्रेण विसर्गस्य विसर्ग एव भवति। विसर्ग एव भवति चेत् तदा रामः स्थाता इति भवति। तत्रापि विसर्गस्य विसर्गः विकल्पः इत्युक्तवन्तः। तत्र यदि विकल्पेन विसर्गः भवति तत्र यदा विसर्गः न भवति तदा पक्षे तावत् विसर्जनीयस्य सः इति सूत्रेण सकारः एव आगच्छति। सकारे कृते तदा रामस्ताथा इति रूपं भवति। एवञ्च तत्र त्रीणि रूपाणि भवन्ति इत्यर्थः। एवमेव हरिः स्फुरति इत्यत्रापि हरिः स्फुरति, हरिस् स्फुरति, हरि स्फुरति इति रूपत्रयम् इति भवति। एवं रूपत्रयं भवति इत्यर्थः। अवगतं वा? अनन्तरम् एकं सूत्रं वर्तते। तत्र किं सूत्रं, कुप्पो कप्पौ च इदमपि सूत्रं पूर्वमेव पाठितं वर्तते। अतः परन्तु विसर्गस्यैव अयं सन्धिः इति मत्वा पुनरेकवारम् अत्र स्मारयति एषः। पुनरेकवारं स्मारयति। कः करोति, कः करोति, तत्र चाद्विसर्गः इत्युक्तवन्तः। अतः विसर्गः अपि भवति, जिह्वामूलीयः अपि भवति। यदा तु उपद्मानीयः भवति तदा उदाहरणं भवति कः पचति, कः पचति इति। एवं कः फलति, कः फलति इति। अनन्तरं सूत्रं विद्यते सोपदादौ इति। सोपदादौ विसर्जनीयस्य सः स्यात् अपदाद्योः कुप्वोः परयोः इति। अत्र विसर्गस्य स्थाने सत्वविदायकम् इदं सूत्रं वर्तते। अस्मिन् सूत्रे विसर्जनीयस्य सः इति सूत्रेण विसर्जनीयस्य इति, एवं कुप्पो कप्पौ च इति सूत्रेण च कुप्पोः इति च अनुवर्तते। अस्य सूत्रस्य अर्थम् एवं वर्तते, विसर्जनीयस्य सः स्यात् अपदाद्योः कुप्वोः परयोः इति। अपदाद्योः अर्थात् अपदाद्योः इत्यनेन किं ज्ञायते, पदं नाम किं, सुप्तिङन्तं पदं, सुबन्तं तिङन्तं च पदं भवति। तथा च अपदाद्योः इत्युक्तत्वात् यत् पदं न भवति तादृशम्, अर्थात् पदं न भवति चेत् तदपि परे भवितव्यः इत्युक्ते परे भवितव्यः, पदं न भवितव्यः। तथा च पदं न भवितव्यं चेत् तत् सः प्रत्ययः एव भवितव्यः इत्यभिप्रायः भवति। तथा च अपदाद्योः कुप्वोः परयोः इत्युक्ते कवर्गपवर्गयोः परयोः कीदृशकवर्गपवर्गः, अपदाद्योः पदसंज्ञा न स्यात् तस्य, तादृश इत्यर्थः। तथा च यत्र यत्र प्रत्ययः, प्रत्यये पवर्गो वा कवर्गो वा भवति चेत् तत्र सर्वत्रापि किं भवति, अनेन सूत्रेण विसर्गस्य सकारः भवति। तथा च सर्वत्र प्राप्ते तत्र नियमं करोति, सर्वत्र न भवति। किन्तु इदं सूत्रं कुत्र प्रवर्तते इत्युक्ते पाशकल्पककाम्येषु इति वाच्यम् इति वार्तिकं वर्तते। पाशकल्पककाम्येषु इति वाच्यम् इति। तथा च अत्र सोपदादौ इति सूत्रस्य
एवं पाशकल्पककाम्येषु तदनुसारम् अनेन सूत्रेण विसर्जनीयस्य सत्वं एतेषु अर्थात् पाशादिशब्देषु परेषु भवति। यतोहि एते चत्वारः अपि प्रत्ययाः एव सन्ति। अतः अपदादिः कवर्गः पवर्गः वा एतेषु एव शब्देषु प्राप्यते। अन्यत्र तु पदादिः एव भवति। उदाहरणं पश्यामः, तत्र पयः पाशम् इत्यस्ति। पयः पाशम् इति, पयः पाशम् इत्यत्र याप्ये पाशप् इति सूत्रेण पाशप् इति प्रत्ययः भवति। पयः यदा कुत्सितं भवति चेत् पयः, तदा किं भवति, पाशप् इति प्रत्ययः भवति। तदा पाशप्रत्यये सति किं भवति, पयः पाशं। तत्र पाश इति पकारः प्रत्ययप्रकारः वर्तते, न पदादिप्रकारः, परन्तु अपदादिप्रकारः। अर्थात् अपदाद्योः कुप्वोः परयोः तदा विसर्जनीयस्य विसर्जनीय एव, तथा च विसर्गः आगत्य पयस्पाशम् इति भवति। एवमेव यशस्कल्पम् इत्यस्ति। यशः कल्पं, यशः कल्पम् इत्यत्र कल्पम् इति तावत् तत्र किञ्चित् सूत्रं वर्तते। यशस् शब्दात् ईषदसमाप्तौ कल्पब्देश्यदेशीयरः इति सूत्रं वर्तते। तत्र ईषदसमाप्तौ किं भोः यशः प्राप्तवान् वा इत्युक्ते किञ्चित् प्रयत्नं करोति चेत् यशः भवति, परन्तु प्रयत्नं न कृतवान्, ईषत् प्रयत्नः न कृतः वर्तते इत्यर्थे कल्पप् इति प्रत्ययः भवति। तदा कल्पप् इति प्रत्यये ककारः प्रत्ययककारः वर्तते, अपदादिः। तथा च तत्रापि यशस् इत्यत्र विद्यमान विसर्गस्य सत्वं भवति, तथा च यशस्कल्पम् इति रूपं भवति। एवमेव कुत्सितार्थे एव कुत्सिते इति सूत्रेण कप्रत्ययः भवति, अथवा स्वार्थे अपि कप्रत्ययः। कुत्सितार्थे कन् इति प्रत्ययः, स्वार्थे क इति प्रत्ययः। तथा च तदा अपि यशस्कः इति, यशस्कः, यशस्कः इत्यत्र तत्र यशस्कम् इति तत्र सकारः भवति, अवगन्तुं शक्यते इति मन्ये। अनन्तरं तत्रैव किं भवति, काम्यच् प्रत्ययः भवति। किञ्चित् काम्यच् इति कश्चन प्रत्ययः, काम्यच् प्रत्ययः अपि तत्र किं भवति, तत्र काम्यच् इति प्रत्यये सति किं रूपं, तत्र पयः किं वर्तते, यशस्काम्यति इति। यश अर्थात् यशः भवतु इति सः काम्यति, तथा काम्यच् इति प्रत्ययः भवति, काम्यच् इति प्रत्ययः। तथा च तत्र काम्यच् इत्यत्र कवर्गः प्रत्ययककारः वर्तते इति कृत्वा तत्रापि किं भवति, अनेन सूत्रेण सकारः आगत्य यशस्काम्यति इति भवति। तत्र अनव्ययस्येति वाच्यम् इति। अत्र प्रत्यये परे विसर्गस्य सत्वं भवति, परन्तु अनव्ययस्येति वाच्यम्। अर्थात् अव्ययविसर्गस्य न भवति। प्रातः कल्पम्, अत्र प्रातर् इति किञ्चित् अव्ययं, तत्र अव्ययविसर्गः प्रातर् इत्यत्र विद्यमानरेपस्य विसर्गः भवति। तथा च विसर्गे सति तत्र अव्ययस्य विसर्गः वर्तते इति कृत्वा तत्र न भवति। अनन्तरं प्रातः कल्पं विसर्ग एव भवति, तत्र वाशरी इत्यादि रूपेण तत्र विसर्गस्य विसर्ग एव, कुप्पो कप्पौ च इत्यादि भवति इत्यर्थः। एवमेव काम्ये रोरेवेति वाच्यं। काम्ये अर्थात् काम्यच् प्रत्यये परे रोरेवेति वाच्यं। ऋत्वस्यैव अयं सकारः भवति। अर्थात् ऋत्वस्य इत्युक्ते उकार अनुबन्धविशिष्टः ऋत्वम् अपरः वर्तते, रेपः अपरः। अर्थात् प्रातर् इत्यत्र स्वरूपमेव रेपः वर्तते, स्वरूपेणैव तत्र रेपः वर्तते। ऋत्वं नाम ससजुषो रुः मतुवसोरुः सम्बुद्धौ इत्यादि सूत्रेण ऋत्वं विधीयते। तत्र ऋत्वे उकारः अनुबन्धलोपः भवति। तथा च तादृश ऋत्वस्यैव ऋत्वविसर्गस्यैव अयं सकारः भवति, न तु अन्यस्य। अतः गिर् काम्यति इत्यस्ति। गिर् काम्यति इत्यत्र
गिर् इत्यत्र रेपः विद्यते, स्वरूपेणैव रेपः, तादृश तस्य विसर्गः भवति। गीः काम्यति इत्यस्ति, गीः इत्यत्र विद्यमानविसर्गस्य सत्वं न भवति काम्यच् प्रत्यये परे अपि। कुतः? रोः एव वाच्यम् इत्युक्तत्वात्। अयं काम्ये रोरेवेति वाच्यम्, अर्थात् रो एव भवति, ऋत्वस्यैव भवति इत्युक्तत्वात् इत्यभिप्रायः अवगतमिति मन्ये। अनन्तरं इणशः इति वर्तते, तत्सूत्रं श्वः कुर्मः। अद्यालं भवति।